सुधा श्रीकांत अम्मा बरे। निवास चिति शरीरोप समाधाने श्वादेश्चक्कः संघे चानौत्तराधर्ये कर्म व्यतिहारे निस्त्रियाम अभिविधौ भाव इन्नुन अभिविधौ भाव इनुन आक्रोशे वन्योर्ग्रह प्रेलिप्सायाम परो यज्ञे नौ वृधान्ये उदिश्रयति यौति पूद्रुवः विभाषाङ्गिरुप्लुवोः अवेग्रहो वर्ष प्रतिबंधे प्रेवणिजाम रश्मौ च वृणोतेराच्छादने पुरौ भुवो वज्ञाने एरच रुदोरप ग्रहवृद्रनिश्चिगमश्च उपसर्गे दह नौ नच व्यधजपोरनुपसर्गे स्वनः सोर्वा यमः समुपनिविशुच नौ गदनदपठस्वनः पणौ वीणायाञ्च नित्यपणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदोरजःपशुषु अक्षे शुग्लः प्रजने सर्तेः ह्वस्सम्प्रसारणञ्चन्यभ्युपविशु आङ्युद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अन्तर्घनो देशे अगारैकदेशे प्रघनः प्रघानश्च उद्धनोत्याधानम् अपघनोऽङ्गम् तवदेव। मस्त, धन्यवाद। सौरभ जी, राम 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 सर। राम। यजयाच यत विच्छ प्रच्छ रक्षो नं स्वपो नं उपसर्गे गोः किः कर्मण्यधिकरणे च स्त्रियां तिन् स्थागापापचो भावे मन्त्रैर्विशेषपचमनविदभुवीरा उदात्तः ऊतियूतिज्यूतिसातिहेतिकीर्त्यश्च व्रजयजोर्भावे क्यप संज्ञायां समजनिषदनिपतमनविदशुंशीघ्रिणिनः क्रियश्च इच्छा अप्रत्ययात् गुरोश्च हलः सिद्भिद्यादिभ्योऽङ्ग चिन्तिपूजिकथिकुम्भिचर्चश्च आतश्चोपसर्गे न्यासश्रन्थो युच् रोगाख्यायां नुल्बहुलं संज्ञायां विभाषाख्यानपरिप्रश्नयो वृञ्च पर्यायार्हर्णोत्पत्तिषु नुच् आक्रोशे नयनिः कृत्यलुटो बहुलं नपुंसके भावेक्तः लुच्च कर्मणि च येन संस्पर्शात् कर्तुः शरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायां गःप्रायेण गोचर संचर वह व्रज व्यजापण निगमाश्च अवेतृ स्रोर्घैं हलश्च अध्यायन्यायोद्यावा संहारा धारावायाश्च उदंकोनुदुके जालमानायः खनो घच ईषद्दु सुषुकृच्छा कृच्छार्थे सुखौ कर्तृकर्मणोश्च भूक्रियोः आतो युच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद् द्यतनवत क्रिया प्रबंध सामीपयोः
भविष्यति मर्यादा वचनैव रस्मिन् काल विभागे चान होरात्राणां परस्मिन् विभाषा लिंग निमित्ते लृङ् क्रियातिपत्तौ भूते च वोतापयोः। तावदेव महोदय, धन्यवाद। विहान राम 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 महोदय। पूर्ण आई वुड लाइक टू टेक मॉक टेस्ट। पूर्ण पादं वदतु। मॉक टेस्ट इत्युक्ते अहं मध्ये मध्ये पृच्छामि, तद् अनन्तरं भवति। इदानीं पूर्ण पादं एकवारं वदतु। पूर्ण पूर्वम् उक्तवान् वा? तर्हि वदतु। उनादयो बहुलं भूतेऽपि दृश्यन्ते हविष्यति गम्यादयः यावत् पुराणि पातयोर्लट् विभाषा गदाकर्ष्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्गोर्ध्वमुक्ति कर्तरि चकारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इनश्च उपसर्गेरुवः समियुद्रुदुवः श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्णियः प्रेदृष्टुश्रुवः निरभ्यो मूल्गोः अन्यार्ग्रहः क्रेधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दो नाम्नि च उदिग्रहः समिमुष्टौ परिण्योर्नीनोद्युताभ्रेशयोः परावनुपात्ययिणः युपयोष्येते पर्याये हस्तादाने चेरस्ते ये निवासचिति शरीरोपसमाधाने स्वादेष्टकः सङ्घ्यातानोत्तराधर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविदौ भाव इनुना आक्रोशे वन्योर्ग्रहः प्रलिप्सायां परौ यज्ञे नौ वृधान्ये यज्ञे समिस्तुवः उदिश्रयति यौतिपुद्रुवः विभाषानिरुप्लुवोः अभिग्रहो वर्षप्रतिबन्धे प्रेवणिजां रश्मौ च वृणोते राच्छादने परौ भुवो वज्ञाने एरच रुदोरप ग्रहवृद्रनिश्चिगमश्च उपसर्गेदः नौण च यथ जपोरनुपसर्गे स्वनः सोऽर्वा यमस्तमुपनिविशु च नौ गदनदपठस्वनः क्वणो वीणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदोरदः पशुषु अक्षशुग्लः प्रजने सर्तेः क्वः सम्प्रसारणं चन्यभ्युपविशु आङ्गियुद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अन्तर्घनोदेशे अगारैतदेशे प्रघणप्रघाणश्च उद्घनोद्यागानम् अपघनोऽङ्गम् करणे यो विदृशो स्तम्भेक च परौघः उपघ्न आश्रये सङ्घोद्घौ गणप्रशंसयोः निघो निमितं द्वितक्त्रिः द्वितोऽथ च यजयो चैव
न्यधिकरणेच स्त्रियां तन्न स्थागा पापचो भावे मंत्र विशेष पचमन विदमूदीमा उदात्तः उति युति ज्योति साति हेति चित्रयश्च हृदय गर्भावेक्यप संज्ञायान समज निषद निपत मन विदशी श्रीन्द्रेण क्रियश्च च इच्छा अप्रत्ययात् गुरोश्च हलः सिद्धिदादिभ्यां चिन्ति पूजि कथि कुम्भिचर्चश्च आतश्चोपसर्ग न्यासश्रन्थो युच रोगाख्यायान्मुल्बहुलं संज्ञाय विभाषाख्यानपरिप्रश्नयोरिञ्च पर्याय अर्हन्नोत्पत्तिशण्वुच आक्रोशेलयनिः प्रत्यल्युटो बहुलं न पुंसके भावेक्तः ल्युच कर्मणि च येन संस्पर्शात् कथञ्च सुखं करणाधिकरणयोश्च पुंसि संज्ञायाङ्घप्रायेण गोचर संचर वह व्रत व्यजापण निगमाश्च अवेतृरोगय अलश्च अध्यायन्यायोद्यावसंहाराधारावायाश्च उदङ्कोऽनुदके दलमानायः खनौघच ईषद्दुःसुषु कृच्छ्रा कृच्छ्रार्थेषु खल कर्तृकर्मणाष्टभूक्रयोः आतो युच छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानुसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद्यतनवत् क्रिया प्रबन्धसामीप्ययोः भविष्यति मर्यादावचने परस्मिन् कालविभागे तान्नहोरात्राणां परस्मिन् विभाषा लिङ् निमित्ते लृङ्क्रियातिपत्तौ भूते च वोताप्योः गर्हाण्यपि जात्वोः विभाषा कथमिलिं च किं वृत्तेलृटौ अनवक्लुप्त्यमर्थयोरकिं वृत्तेऽपि किञ्चिदस्यर्थेषु नृट् धातु यदोर्लिङ् यत्र यत्रयोः गर्हायां च चित्रीकरणे च शेषृडयदौ उताप्योऽसमर्थयोर्लिङ् कामप्रवेदने कच्चिति सम्भावने लमिति चेत् सिद्धप्रयोगे विभाषा धातौ सम्भावनवचने यदि हेतु हेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ लोट्च समानकर्तृकेषु तुमुन् समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेषु लिङ् लोटौ इच्छार्थेभ्योमाने विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्नप्रार्थनेषु लिङ् कृत्याश्च लोट्च प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च लिङ्गे लोट् अधीष्टे च कालसमयवेलासु तुमुन् लिङ् यदि कृत्यतृचश्च आवश्यकाधमण्ययोर्णिनिः कृत्याश्च शकिलिङ् च आशिषि लिङ् लोटौ कृतौ च संज्ञायां मानिलं स्मोत्तरे लं च उणादय इमो निवास व्यथ च पोरपघन इच्छालश्च इति पाणिनीयसूत्रपाठे तृतीयाध्यायस्य तृतीयपादः वीडियो आन् करोतु विहान् महोदय.
अम्यम भवान इदानीं कस्यां कक्षायां पठति विहान महोदय कस्यां कक्षायां पठति भवान थर्ड स्टैंडर्ड ओके धन्यवाद वी विल क्लोज द क्लास हियर टुडे टुमारो वी विल कंटिन्यू येन अक्षर समाम नायम अधिगम्य महेश्वरात कृष्ण व्याकरणम प्रोक्तम तस्मै पाणिन ये नमः स्वस्ति प्रजाः परिपालयन् ताम् न्यायेन मार्गेण भूता समस्ता सुखिनो भवन्तु राम राम राम